इयं आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको नवनीत मिश्रः। अग्रे मुख्य वार्ताः। प्रधानमंत्री नरेन्द्र मोदी स्वसंसदीय क्षेत्रे कोरोना महामारी स्थितिम् अभिलक्ष्य एकं समीक्षोपवेशनं कृतवान्। केन्द्रीय सर्वकारेण प्रतिपादितं यत् गमनागमनेष् प्रवर्तितैः प्रतिबन्धनैः सूच्यौषधीकरणे अवरोधः न भवेत्। इफको इति सहकारी संघेन गुजरात राज्ये 200 घनमीटर परिमितस्य प्रतिहोरा क्षमतायाः एकस्य प्राणवायोः उत्पादन संयंत्रस्य स्थापना करिष्यते। अपि च आईपीएल श्रृंखलायाम् अद्य चेन्नई सुपर किंग्स राजस्थान रॉयल्स दलयोर्मध्ये प्रतिस्पर्धा भविष्यति। प्रियाः श्रोतारः, कोविड 19 इत्यस्याः संक्रमणे वृद्धि पुनर्जायते। एतदर्थं निवेद्यते यत् असावधानतायाः आचरणं मा व्यवहरन्तु। सममेव 45 वर्षात् अधिकैः सर्वैः जनैः सूच्यौषधं स्वीकरणीयम्। भवन्तः भवत्यः च सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकृत्य सुरक्षिताः भवन्तु। मुखनासिकावरकं सन्धारयन्तु, दैहिकदौर्यं परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। प्रधानमंत्री नरेन्द्र मोदी स्वसंसदीय क्षेत्रे कोरोना महामारी स्थितिम् अभिलक्ष्य एकं समीक्षोपवेशनं कृतवान्। अत्र तेन सबलं प्रतिपादितं यत् महामार्याः विरुद्धे संघर्षे परीक्षणस्य अभिज्ञानस्य उपचारस्य रीतेः अनुपालनम् आवश्यकम्। स्वसंसदीय क्षेत्रे प्रधानमन्त्रिणा प्रोक्तं यत् संक्रमितानां जनानां सम्पर्के आगतानां जनानां शीघ्रमेव अभिज्ञानं कृत्वा परीक्षण प्रतिवेदनं दीयताम्। केन्द्रीय सर्वकारेण प्रतिपादितं यत् गमनागमनेष् प्रवर्तितैः प्रतिबन्धनैः सूच्यौषधीकरणे अवरोधः न भवेत्। केन्द्रीय स्वास्थ्य परिवार कल्याण मन्त्रालयस्य अपर सचिवेन डॉ मनोहर अग्नानी इत्यमुना राज्येभ्यो केन्द्रशासित प्रदेशेभ्यो च लिखिते एकस्मिन् पत्रे प्रतिपादितं यत् कोविड सूच्यौषध केन्द्रेष् सूच्यौषधीकरणं निर्बाधरूपेण प्रवर्तेत्। सममेव सूच्यौषधाभियान केन्द्राणि पृथक् भवने स्थाने वा भवेयुः, येन सूच्यौषधेन लाभार्थिभ्यो जनेभ्यो संक्रमणं न भवेत्। केन्द्र सर्वकारेण प्रोक्तं यत् राज्यैः केन्द्रशासित प्रदेशैश्च प्राणवायोः ऑक्सीजन इत्यस्य औद्योगिक प्रयोगस्य प्रतिषेधं कर्तुम् आवश्यकं कार्यं करणीयम्। केन्द्रीय गृह सचिवेन अजय भल्ला इत्यमुना लिखिते एकस्मिन् पत्रे संसूचितं यत् अयं निर्णयः राज्येष् कोरोना रुजया गभीर रूपेण पीडितानां जनानां उपचारे प्राणवायोः अभ्यर्थनायां वृद्धिम् अभिलक्ष्य गृहीतः। अवधेयास्पदम् अस्ति यत् केन्द्रीय सर्वकारेण पूर्वे एव अप्रैल मासस्य 12 दिनांकतः प्राणवायोः औद्योगिक उद्देश्येन आपूर्तिः प्रतिषिद्धीकृता आसीत्। इफको इति सहकारी संघेन गुजरात राज्ये 200 घनमीटर परिमितस्य प्रतिहोरा क्षमतायाः एकस्य प्राणवायोः उत्पादन संयंत्रस्य स्थापना करिष्यते। अनेन प्राणवायोः अल्पतया कोरोनातः गभीररूपेण पीडितानाम् उपचारे सौविध्यं भविष्यति। केन्द्रीय रेल वाणिज्य मन्त्री पीयूष गोयल प्रोक्तवान् यत् कोविड संक्रमणं रोद्धुं केन्द्रीय सर्वकारैः अहर्निशं राज्यानां साहाय्यं क्रियन्ते। अनेनैव अयं निर्णयः गृहीतः यत् प्राणवायोः वाहक ट्रक यानानां रेल माध्यमेन परिवहनस्य अनुमतिः प्रदत्ता। सममेव राज्येभ्यो प्राणवायोः आपूर्ति द्रुतगत्या सुनिश्चीकर्तुं हरित क्षेत्रस्य निर्माणं क्रियते। रक्षा अनुसन्धान विकास संघटन इत्यस्य कोविड विशेष चिकित्सालयाः अद्य प्रभृतिः सेवायां प्रवर्तते। अस्मिन् 500 शय्याः भविष्यन्ति। केन्द्रीय स्वास्थ्य मन्त्रिणा डॉ हर्षवर्धनः प्रोक्तवान् यत् अद्य प्रभृतिः 50+200 शय्याः प्रयोगार्थं सिद्धाः सन्ति। गतदिने आईपीएल क्रिकेट श्रृंखलायां रॉयल चैलेंजर्स बेंगलुरु इति दलेन कोलकाता नाइट राइडर्स इति दलम् 38 धावनांकैः पराजितम्। तत्रैव एकस्याम् अन्यस्यां स्पर्धायां दिल्ली कैपिटल्स इति दलेन पंजाब किंग्स इत्येतत् दलं 6 क्रीडकैः पराजितम्। श्रृंखलायाम् अद्य चेन्नई सुपर किंग्स राजस्थान रॉयल्स दलयोर्मध्ये प्रतिस्पर्धा भविष्यति। इति वार्ताः।